श्रीमद् आञ्जनेय अष्टोत्तर शतनाम स्तोत्रम्। श्रीगणेशाय नमः। ॐ मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कवलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्माशस्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः
कुमार ब्रह्मचारी च रत्नकुण्डल दीप्तिमान् सञ्चलद्दाल सन्नद् लम्ब मानसिकोज्ज्वलः गन्धर्व विद्या तत्त्वज्ञो महाबल पराक्रमः कारागृह विमुक्ता च श्रृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्माशस्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद् लम्बमानसिकोज्ज्वलः गन्धर्वविद्या तत्त्वज्ञो महाबलपराक्रमः कारागृह विमुक्ता च श्रृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता
महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीता समेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीता समेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः
परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कवलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्माशस्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः
लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी राम भक्तो दैत्यकार्य विघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादन शैलस्थो लङ्कापुरविदाहकः सुग्रीव सचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कवलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीव सन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृति पण्डितः चतुर्बाहु दीनबन्धुर् महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीव वामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीता समेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्य विघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादन शैलस्थो लङ्कापुरविदाहकः सुग्रीव सचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कवलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीव सन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृति पण्डितः चतुर्बाहु दीनबन्धुर् महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीव वामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ
ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीता समेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षोविध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कवलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीता समेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षोविध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः
विद्यासम्पत्प्रदायकः कपिसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर् महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीता समेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात् इति श्रीहनुमदष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।